श्री दत्त नक्षत्रमालिका स्तोत्रम्। गोदावर्या महानद्या उत्तरे सिंहपर्वते सुपुण्ये माहुरपुरे सर्वतीर्थसमन्विते जग्नेत्रेरनसूयायां प्रदोषे बुधवासरे मार्गशीर्ष्यां महायोगी दत्तात्रेयो दिगम्बरः मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं दधानः षड्भुजैस्त्रास्मा योगमार्गप्रवर्तकः भस्मोद्धूलितसर्वाङ्गो जटाजूटविराजितः रुद्राक्षभूषिततनुः शाम्भवी मुद्रयायुतः भक्तानुग्रहकृन्नित्यं पापतापार्तिभञ्जनः बालोन्मत्तपिशाचाभः स्मतृगामी दयानिधिः यस्यास्ति माहुरे निद्रा निवासः सिंहपर्वते प्रातः स्नानं च गङ्गायां ध्यानं गन्धर्वपत्तने कुरुक्षेत्रे चाचमनं धूतपापेश्वरे तथा विभूतिधारणं प्रातः सन्ध्या च करहाटके कोल्लापुरेस्य भिक्षा च पाञ्चालेऽपि च भोजनं दिनगोविठ्ठलपुरे तुङ्गापानं दिने दिने पुराणश्रवणं यस्य नरनारायणाश्रमे विश्रामो सरदे सायं सन्ध्या पश्चिमसागरे कार्त्यवीर्यार्जुनायादाब्द्योर्गर्धिमुभयं प्रभुः स्वात्मतत्त्वञ्च यदवे बहुगुर्वाप्तमुत्तमम् आन्वीक्षिकी मलर्कार्य प्रह्लादायत गीयते आयुराजाय च वरान् साध्येभ्यो मोक्षसाधनम् मन्त्रांश्च विष्णुदत्ताय सोमकान्ताय कर्म च स एवाविरभूद्भूयः पूर्वार्णवसमीपतः भाद्रे मासी सिते पक्षे चतुर्थ्यां राजविप्रतः सुमत्यां प्राक्सिन्धुतीरे रम्ये पीठापुरे वरे य आचारव्यवहृत्तिप्रायश्चित्तोपदेशकृत् निजाग्रजावन्दपङ्गो विलोक्य प्रव्रजन् सुधिः माता पित्रोर्मुदे दृष्टिं गतिं ताभ्यामुपानयत् महीं प्रदक्षिणीकृत्य गोकर्णे त्र्यब्धमावसन् ततः कृष्णातटं प्राप्य मर्तुकामां सपुत्रकां निवर्त्य ब्राह्मणीं मन्दं प्रदोषं व्रतमादिशत् तत्पुत्रं विबुधं कृत्वा तस्या जन्मान्तरे प्रभुः पुत्रो भूत्वा नरहरिनामको देश उत्तरे काञ्चने नगरेऽप्यम्भामानयद्विपदो विभुः मासि पौषे सिते पक्षे द्वितीयायां शनेर्दिने जातमाप्त्रोऽपि चोङ्कारं पपाठाथापि मूकवत् सप्ताब्धान् लीलया सित्वा नानाकौतुककृत् प्रभुः उपनीतो पठद्वेदान् सप्तमे वत्सरे स्वयम् आश्वास्य जननीं पुत्रद्वयदानेन बोधतः काशीं गत्वाष्टाङ्गयोगाभ्यासी कृष्ण सरस्वतीं कृत्वा गुरुं यतिर्भूत्वा वेदार्थान् सम्प्रकाश्य च लुप्तसन्न्यासि धर्मं च तेनेतूर्याश्रमं भुवि मेरुं प्रदक्षिणीकृत्य शिष्यान् कृत्वापि भूरिशः पितृभ्यां दर्शनं दत्त्वा द्विजं शूलरुजार्दितं कृत्वा नाम यमाश्वास्य सायं देवं महामतिम् अब्धं स्थित्वा वैद्यनाथक्षेत्रे कृष्णातटे ततः भिल्लवाट्यां चतुर्मासान् विभुर्गत्वा ततोग्रतः नृसिंहवाटिकाक्षेत्रे 12 वसन् सुधी तत्र स्थित्वापि गन्धर्वपुरमेत्यावसन्मठे जीवयित्वामृतान् दुग्ध्वा वन्ध्यां च महिषीं हरि विश्वरूपं दर्शयित्वा यतयो विश्वनाटकः बह्वीरमानुषीर्लीलः कृत्वा गुप्तोऽपि तत्र च य आस्ते भगवन् दत्तः
सोऽस्मान् रक्षतु सर्वदा। या 27 श्लोकै कृता नक्षत्रमालिका तद्भक्तेभ्योऽर्पिता भक्ता भिन्न श्रीदत्ततुष्टये। 12श्यामाश्विने कृष्णे श्रीपादस्योत्सवो महान् माघे कृष्णे प्रतिपदि नरसिंहप्रभोस्तथा। इति श्री वासुदेवानन्द सरस्वती विरचित नक्षत्रमालिका स्तोत्रं सम्पूर्णम्।